ॐ पौर्णमासी शशधरकिव यः प्रस्फुरन्निस्तरङ्गः निस्तरङ्गं चिद्व्योमस्फारनादरुचिभिसरलसद्बिन्दुवक्त्रोन्मिमालम् आद्यस्पन्दस्वरूपी प्रतयति सकृदोङ्कारशुण्डः क्रियाद्रिक् दन्त्यास्यूयं हठात्वः प्रदहतु दुरितं शमयतु दुरितं शक्तिजन्मा गणेशः दन्त्यास्यूयं हठाद्वः प्रदहतु दुरितं शक्तिजन्मा गणेशः। सम्पदं नमो नारायण नारायण। द्वित्वादिनमहं व्याप्तवानामासं सम्पदः क्या भगवान? दिनद्वयमहं व्याप्तवानामासं तत् उचित न भवन्ति। चिल्लोचनेन सततम् अत्र ग्रंथारंभ हेतु अनुबंधः एवं प्रस्तूयते। यदि पूर्णभावं लब्धुं चेतः शिवमीक्षितुम् अन्वये च अन्वये सद्भावम् अभीप्स्यते। चिल्लोचनेन सततं शिवम् ईक्षितुं भवतां चेतः तर्हि इमां समुपाध्वम् अस्य यः विचारः जातः। इदानीं हृद्गुहाम् अभिलषन्नहन्तया दिक्क्रिया जो पठ्यतां भविवत्। जी स्वामी किरण हृद्गुहाम् अभिलषन्नहन्तया हृद्गुहामविलसन्न हन्तया दृक्क्रिया वपुरदृक्क्रियापदम् दृक्क्रिया वपुरदृक्क्रियापदम् सन्दमेमि समभावदं शिवम् सन्तमेमि समभावदं शिवम् सख्यः निरमुना हि सूयते। तस्य हानिरमुना हि सूयते। हृद्गुहाम् अभिलषन् अहन्तया दृक्क्रिया वपुरदृक्क्रियापदम्। अथ हृद्गुहाश्रिता अविद्याकार्या पूर्णाहंता रूपग्रंथेः सर्वानर्थमूलभूतायाः छेदाय सर्वानर्थमूलभूतायाः छेदाय स्वतादात्म्येन शिवाद्वैतरूपां शिवप्रतिपत्तिम् आश्रयते। पुरा यदि चिल्लोचनेन सततं शिवमीक्षितुं तत्र शिवलोचनेन सततं शिवस्य यत् सद्भावः विमर्शः तत्र विमर्शः भवति। अनवरतं विमर्शः तत्र तस्मिन् कदानीम् अपि चैक्यकोटौ प्रवेशः न भवति। तादृशं चिल्लोचनेन सर्वत्र चिन्मयत्वं सद्वितीयत्ववर्ज्यः शिवं यदि भवताम् ईक्षितुं चेतः तर्हि इमां समुपास्यताम्। हृद्गुहाश्रित अविद्या कार्य अपूर्णाहंतारूपग्रंथि सर्वानर्थमूलभूतायाः छेदाय हृद्गुहाम् अभिलसन् अहंतया दृक्क्रिया पुरत स्वतादात्म्येन शिवाद्वैत दृष्टिरूपां शिवप्रतिपत्तिम् आश्रयते। अहंतया पूर्णाहंतायाः स्मारेण हृद्गुहायां पूर्णाहंतायाः स्मारेण ये दृक्क्रिया वपुः अदृक्क्रियापदं सन्तमेमि समभावदं शिवं सख्यहानिरं मायि
इष्यति। अत्र अहन्तया हृद्गुहायां संविदरूपतादात्म्य तादात्म्य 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 संविदरूप तादात्म्य विभ्रम मूलकेन अहं शब्द प्रत्यय गोचरत्वेन हृद्गुहां हृदयमेव अविद्यारूप तमः छन्नत्वेन संविदरूपाम् आवरकत्वेन च गुहा। हृद्गुहा इत्यस्य अत्र व्याख्यात्रेण कश्चित् भिन्न एव अर्थः कृतः। हृद्गुहा यद्यपि तु योष्णुते सोष्णुते सर्वान् कामान् इति तैत्तिरीयाणां पाठः वर्तते, यो वेद निहितं गुहायां, किन्तु अत्र गुहायाम् इत्यस्य अर्थः हृदग्रन्थि, यत्र हृदयग्रन्थिः वर्तते तस्य नाम भवति हृद्गुहा। अत्र हृदयग्रन्थिः भवति पराहन्तायाः संकोचात्मिका अपराहन्तायाम् अभिनिवेश हेतुभूता। तया हृदग्रन्थया हृद्गुहायां हृदयम् अवेदरूप अविद्यारूपतमा छन्नत्वेन संविद्रूपात्मा आवरकत्वेन च गुहा। तत्र स्वसंविदाकारतया अवस्थितिः भवति शिवस्य, तत्र स्वरसतोऽपि भवति शिवस्य परा वाक् अविनाभूतस्य परावाक् अविनाभावभूतस्य शिवस्य स्वरतोऽपि ये तत्र स्वात्माभेदेन पराहन्तारूपेण अभ्युपगमः भवति सर्वेषाम् आब्रह्मस्तमपर्यन्तम्। किन्तु हृद्गुहायां यद्भवति तत्र उपास्य ब्रह्मण किञ्चित् भेदालम्बनपूर्वकं भवति। तर्हि एव श्रीमद्भागवते उक्तम् उदरमुपासते यऋषिवर्तमसु पूर्वपदृशः परिसरपद्धतिं हृदयमारुणयोदहरम्। हृदये किञ्चित् भेदाग्रहपूर्वकं ये महावाक् साक्षात् स्वात्मा भेदेन शिवत्वाभ्युपगमे असमर्थाः तेषां हृदयादिषु उपास्यत्वेन किञ्चित् उपास्योपासकभावम् आसाद्य एव परमेश्वरस्य तत्र दृक्क्रिया दृक्क्रिया वपुः तस्य भवति। वपुः इत्यनेनैव किञ्चित् स्थौल्यं किञ्चित् किञ्चित् प्रमेयत्व साङ्कर्यं प्रतीयते। संविदरूपात्मावरगत्वेन च गुहा ताम् गुहायां तमः छन्नत्वात् संविद्रूपस्य अत्र संविद्रूप इत्यनेन स्वसंविदाकारस्य आवारगत्वेन आच्छादकत्वेन हृदयगुहा तमश्छन्नत्वेन अभिलषन् परमप्रेमास्पदत्वेन कामयमानः। अभिलषन् अहन्तया अत एव हृद्गुहातादात्म्यात् दृक्क्रियावपुः स्वभावतो दृग्वपुः क्रियावपुश्च अहं शिवस्य सर्वदा चिदानन्देच्छा ज्ञान क्रियारूपत्वात् अदृक्पदं तत्र दृक्क्रियावपुः अदृक्क्रियापदम् दृक्क्रिया वपुः तत्र दृक्क्रिया शक्ति संवलितः शबलित शिवः वपुः अर्थात् किञ्चित् स्थौल्यं प्राप्नोति। तयैव तत्र चैत्यवर्यः चैत्यसङ्कोच विनिर्मुक्तः अदृक् क्रियापदम् तत्र अदृक्क्रियापदं दृक्क्रियादिभ्यः यदृक्क्रिया शक्तीनां स्वातन्त्र्यशक्त्यां स्वातन्त्र्यशक्त्याः परमेश्वर अविनाभावभूतात् स्वमहिम्नि शान्त निष्प्रस्फुरन् निस्तरङ्गः निस्तरङ्ग समुद्रवत् शिवा यदानीं स्थीयते तद्भवति स भवति तद्भवति क्रियापदम्। और किञ्चित् उच्छलत्तया शिवस्य भवति अभिलषन् अहन्तया दृक्क्रिया वपुः तत्र दृक्क्रिया वपुः अदृक्क्रियापदम् दृक्क्रियावर्यं पदं दृक्क्रिया शरीरं सन्तमेमि समभावदं शिवम् एनं समभावं तत्र व्युत्थान और व्युत्थान संहार व्युत्थान प्रसरदशायां समत्वेन देशिकवर्यस्य तावान् भवति व्युत्थानदशायामपि और व्युत्थानदशायामपि यावान् प्रसरः भवति विश्वोन्मेषदशायां विश्व
संहारद कलिलावस्थायामपि तावानेव भवति। कथं भवति? नित्य सर्वदृक् स्वरूपत्वात्। परमस् प्रेमास्पदं कामयमानः अहम् अर्थात् महाकविः कालिदासः अत एव हृद्गुहा तादात्म्यं दृक्क्रिया वपुः स्वभावतु दृग्वपुः क्रियावपुश्च अहं शिवस्य सर्वदा चिदानंद इच्छा ज्ञान क्रियारूपत्वात्। अदृक्क्रियापदं दृशो ज्ञानस्य क्रियायाः पदं विषयो न भवति। दृशः दृष्टु तथा भूतम् स्वसंविदाकारतया स्वप्रकाशात्मना दृक्क्रियापदादि अतीतत्वात् तत्र दृक्क्रियापदं न भवति। अतएव अदृक्क्रियापदम् इति परमेश्वरः अत्र एवं विधा निरूप्यते। अदृक्क्रियापदं दृशो ज्ञानस्य क्रियायाश्च पदं विषयो न भवति इति अदृक्क्रियापदं स्वयं प्रकाशसंविदरूपत्वेन आवेद्यं क्रियाकर्मत्वाभावेन च आकार्यं सन्तं कालत्रयाबाध्यत्वेन सद्रूपम् सन्तमेनि समभावदं शिवम् एनं सन्तमेनं ततो विदुः। असन्नेव भवति असद्ब्रह्मवेद चेत् सन्तमेनं ततो विदुः इति श्रुति तात्पर्यम् अपि अत्र निगृहीतं वर्तते। सन्तमेनि समभावदं समभावप्रापकं शिवं समभावप्रदं शिवं सन्ततं संतम एति सद्रूपतया एव। तो सद्रूपं किम्? अकार्यं सन्तं कालत्रया बाध्यत्वेन सद्रूपम्। अत्र सत् इति पदेन यद्यपि सद्रूपम् अत्र सदादिविशिष्टं सदा सद्विशिष्टम् असद्व्यावर्तनाय सत् इति विशेषणं तत्र किं भवति? लक्षणया स्वरूपलक्षणया ब्रह्मणः निरूपणं भवति सदादिविशिष्टं सत्यं ज्ञानमनन्तं ब्रह्म इत्यादिवत्। आगमिकानां पक्षे अपि सत्तया शिवं कालत्रयाबाध्यत्वा बाध्यत्वेन सद्रूप कालत्रय अबाध्यत्वेन सद्रूपं त्रिकालाबाध्यत्वात् सद्रूपं स्वाद्वैत दृष्ट्या स्वदृष्टुः समभावं स्वस्वाम्यप्रदम्। शिवः तत्र किं ब्रह्मैव भवति। ब्रह्मैव भवति। ब्रह्मविदाप्नोति परं ब्रह्मैव भवति। ब्रह्मज्ञानेन ब्रह्मज्ञः यथा ब्रह्म एव भवति एवं शिवज्ञः शिवतत्त्वज्ञः स्वात्माभेदेन शिवम् अभ्युपगम्य शिव एव भवति। तो सन्तमेमि समभावदं शिवम् समभावदं स्वात्मभावं वितरति। परमेश्वरः यतो हि परमेश्वरदृश्या नास्ति किमपि द्वैतं पौर्वापर्यं यद्वा उच्चावचत्वम् उत्कृष्टत्वापकृष्टत्वं परमेश्वरदृश्या नैव भवति। तो तादृशं शिवं समत्वेन सदैव यथा स्वसंविदाकारतया सदैव प्रकाशमानं राजमानं शिवं स्वसंविदाकार भावं प्रापयति। सन्तमेमं समभावदं शिवं समभावदं शिवं सन्तम् एमि। शिवं मलत्रयशून्यत्वेन तत्र कालत्रयावच्छिन्नत्वेन कालत्रय अनवच्छिन्नत्वेन सद्रूपत्वं सन्तमेनं ततो विदुः। शिवं सद्रूपं शिवम् अहम् एमि प्रत्येव। कालत्रयशून्यत्वेन मलत्रयशून्यत्वेन आणव मायीय कार्मणमल मलस्पर्शरहितत्वं मलानां मलसंपर्कशून्यत्वं शून्यत्वेन परमेश्वरं शुद्धसंविदरूपं आमनाम इति स्वात्मत्वेन नित्यसन्निहितम् अपि अज्ञातत्वेन दूरस्थितम् इव स्वतादात्म्यदृष्ट्या प्रपद्ये। अत्र प्रपत्तिः नाम स्वात्माभेदेन प्रपत्तिर्न भवति। यथा भक्त्यातिशयेन अतीव विरक्तस्य भक्त्यातिशयेन आवेशः जायते हरे केवलम् आत्मसात् कुरु
तो तत्र भेदाग्रह प्रपत्तिः नाम अत्र प्रपत्तिः तत्र षड्विधः शरणागतिः यद्वा प्रपत्तिः पादयोः निपातादि प्रपत्तिः अत्र नाभिप्रेता किन्तु स्वात्म तादात्म्य दृष्ट्या प्रपद्ये यतत्र प्रपद्ये इत्यस्य जानामि यत् प्रत्यभिजानामि इत्यपि अर्थः व्याकरण दिशा साधितुं शक्यते यतः अमुना सद्रूप शिवाद्वैत दर्शनेन गुणाहंतारूपेण सख्यहानिः हृदय गुहायां संविदरूपतादात्म्य विभ्रम रूपस्य आत्मसख्यस्य हानिच्छेदः सूयते उत्पाद्यते इति ये सख्यहानि द्वासुपर्णा सयुजा सखाया समानं वृक्षं परिशस्व जाते अत्र सखी सख्यभाव जीवशिवः परमशिवेन एकस्मिन्नेव अधिष्ठाने तत्र किंचित कर्तृत्व कंचुकितः परमशिव अकंचुकितः परमशिवः कंचुक और मलत्रय स्पर्शरहितः परमशिवः मलाखतः कंचुक अवच्छिन्नः जीवशिवः उभयोः एक समाने वृक्षे परिशस्व जाते द्वासुपर्णा सयुजा सखाया अनयोः सख्यहानिः एकस्तु सख्यहानि कश्चित् राम चैत्रः मैत्रस्य सखा तो उभयोः किं भवति अर्धसम्बन्धात् सख्यहानिः भवति इदानीम् अर्धसम्बन्धात् यूयं यूयं वयं वयम् अर्धसम्बन्धात् सख्यहानिः एक प्रकार एकविधः सख्या द्वितीयः सख्यहानिः उभयोः तादात्म्यातिशयात् अत्र भर्तृहरिः ये श्लोकः वर्तते रामसलाई महाभागा आवां वयं वयं यूयम् इत्यासीन् मतिरावयोः तद्भवति सख्यः तत्र मैत्र्याः अत्यधिक प्रगाढतया यदानीं आवां वयं वयं यूयम् तत्र युष्मदस्मद् प्रत्ययोः भेद एव प्रगाढयः प्रगाढ सख्यभावेन विगलितम् किन्तु यत्र भवति सख्यहानिः तत्र सख्यहानिः विप्रकारा एकस्तु भेदातिशयेन न जाने किमभूत् यस्मात् एनं यूयं यूयं वयम् अर्थसम्बन्धात् यूयं यूयं वयं वयं तत्र सख्यहानिः तो समाने तयोरन्यपिप्पलं स्वादुवत्ति एकस्य कर्तृत्व भोक्तृत्व सुखित्व दुःखित्व संसारित्वं जीवशिवस्य परमशिवस्य नित्यशुद्धबुद्धमुक्त स्वभावस्य जीवशिवस्य उभयोः अत्यंत वैषम्यात् सख्यहानि मैत्री समानात् अनिविच्छे उभयोः अतीव वैषम्यात् मैत्री न भवति सख्यहानिर्न भवति द्वितीया सख्यहानिः यदानीम् उभयोः भेद एव विगलितम् यत् भेदस्यैव अवसरः नास्ति उभयोः समानाधिकरण्येन तत्तत् जीवैश्वर उपाधीनां निरासे कृते सति तदानीम् एक एव अवशिष्यते तत्र द्विप्रकारा अत्यंत अभेदेन सख्यहानिः द्वितीया अर्थसम्बन्धात् इदानीम् अर्थसम्बन्धात् यूयं यूयं वयं वयम् अत्र महाकविना कीदृशी सख्यहानिः सख्यहानि अमुना हि दृश्यते एकस्तु अविद्या दृक्क्रिया शक्ति अवच्छिन्नः दृक्क्रिया शक्ति संपृक्तः स्वातंत्र्य शक्ति सबलितः परमशिवः इदंकारास्पदत्वभ्रमेण यादृशः प्रतीतः तस्य परमशिवेन सुप्रकाशात्मना सुसंविदाकारेण परमशिवेन यः तादात्म्यं यदानीम् अनुभूयते स्वात्मा भेदेन यदानीं परशिवस्य अभ्युपगमः प्रत्यभिज्ञानं वा भवति तदानीं ज्ञानेच्छा क्रिया दृक्शक्ति व्यवधानं येति तो अस्य ज्ञान क्रिया स्वातंत्र्य ज्ञान क्रिया दृक्शक्ति व्यवधाने असति तत्र कोऽपि अन्यः सद्वितीयत्वाभावात् न क्वापि सख्यं न तु तत्र सख्यभावः सख्यहानि अमुना हि सूयते अत्र दृश्यते सूयते इति द्विप्रकारः तत्र पाठभेदान् उत्पाद्यते सख्यहानिः सख्यस्य हानिरुच्छेदः सख्यः तत्र समानख्यातिः पातञ्जलिः तत्र ये किं वर्तते रामसलायजी सन्ति क्वचित् प्रस्थिताः
रामचन्द्रमहाभागाः सन्ति सख्यहादिर्भवति समानख्याताः समानख्यातयः सख्याः एवम् आचार्य। ये सप्तमी तिथौ न पुनन्तो अस्मिन् मन्त्रे अस्य व्याख्यानं चेत् सप्तमी तिथौ न पुनन्तो इति अस्य वाम सूक्तस्य ऋचा वर्तते। एवम् एवम् सख्यहानिः तु तत्र समानख्यातयः सख्याः। तो समानख्याति किं वर्तते समानख्याति तत्र यत्र सखायो सख्यानि जानते द्रैषां लक्ष्मीर्निहिताधिवाचे तत्र सखा इति पदस्य अर्थः मन्ये यत्र ग्रन्थकारेण भाष्यकारेण समानख्याति इति प्रोक्तम्। सत्यं तो समानख्यातिः सद्वितीये सत्ये एव समानख्यातिर्भवति। सद्वितीयं तर्हि एव समानख्यातिः सद्वितीयाभावे तत्र तत्र कः किं पश्येत् एवं यत् सर्वम् व्याधिया एवं सर्वम् आत्मैव आत्मैव सर्वं भवति। एवं स्वात्माभेदेन अभ्युपगमे सति सद्वितीयत्वापादकानां हेतूनां अभावे अन्यः कोऽपि तत्र नान्यत् पश्यति नान्यत् शृणोति नान्यत् विजानाति इत्यादि दशायाः प्रापकत्वेन हानिः सख्यः सद्वितीयापेक्षा हानिः सख्यः भूयते। किञ्च पूर्णाहन्तात्मभावेन कृत्रिमाहन्तयामिना आत्मानमात्मना साक्षात् यः पश्यति स पश्यति। ये न जाने कुतस्मात् उदाहृतं रहस्यागमात्। तो कृत्रिमाहन्तयामिना कृत्रिमा अहंता पराहंता शून्य प्रमातृत्वं मन्दिरेण परिचिन्न प्रमातृत्वं विहाय पूर्णाहन्तात्मभावेन शिवस्य स्वात्मा भेदेन अभ्युपगमे कृते सति शिववत् अहमपि स्वप्रकाशात्मा स्वसंविदाकारः एवं यः आत्मना साक्षात् पश्यति स पश्यति तस्यैव दर्शनम्। अन्येषां तु केवलं दृश्यविभ्रममात्रम्। सत्यमाचार्य। दृष्टा प्रमेयकोटौ कदानीमपि नावरति। तो दृश्यः परमशिवः दृश्यः नैव भवति। यः परमशिवः दृश्यः दृश्यत्वावच्छिन्नः स परमशिव एव न भवति। एवम् उभयोः कदानीमपि उभयोः ऐक्याभावे तत्र अन्यथानुपपत्तिः यत्र वर्तते। आत्मना साक्षात् यः पश्यति स पश्यति अथ साम्प्रतं यः पश्यति आत्मन्येवात् उपनिषदापि आत्मन्येवात्मा आत्मन्येवात्मनात्मानं मानं यः पश्यति कान्तोदान्त उपरतस्थितिक्षो विद्वान् श्रद्धावित्तो भूत्वा आत्मन्येवात्मानम् अनुपश्यति। सत्यमाचार्य। सति दृग्दृश्य विभागे तत्र सख्यभावः विगलिते दृग्दृश्य भेदे केवलं तत्र चिल्लोचनेन चिदात्मना अवस्थितः शिवः यदि सात्मा भेदेन अभ्युपगम्यते तर्हि स तु तत्र सख्यहानिः सद्वितीय सहिष्णुः सख्यभावः तत्र नावशिष्यते। तो संयुक्तयोः आगमोक्त षडध्वनाम् अभिन्न निमित्तोपादानत्वं वर्णयन् तौ अभीष्टसिद्ध्यर्थं ध्यानचित्रया बुद्ध्या प्रपद्यते। याहमित्युदिता वाक्परा च सा यः प्रकाशलुलितात्मविग्रह यौ मिथः समुदिताओ इहं मुखौ पट्यताम् ओ भवीजे। याहमित्युदितवाक्पराचसा यः प्रकाशलुलितात्मविग्रहः इह प्रकाशलुलितात्मविग्रहः यौ मिथः समुदिता विहौन्मुखौ यौ मिता समुदिता विहोन्मुखौ
औषधपितरौ श्रये शिवौ। तौ षडन्तु पितरौ श्रये शिवौ। तत्र अस्मिन् ये आगमरहस्यम् अत्र उच्यते। तो आगमरहस्यम् अत्र कथं प्रतिपाद्यते? सर्वादौ षडध्वपितरौ श्रेये। षडध्वपितरौ षडस्थेषु षडस्थप्रपञ्चे अध्वत्रयं भवति प्रकाशात्मः। अपरः भागः भवति, अपरः अर्थत्रयं भवति विमर्शात्मः। तो उभयोः ऐक्यं। तत्र प्रकाशात्मः शिवेन अधिष्ठितम् और विमर्शात्मः शक्त्या अधिष्ठितम्। तो यौ मिथः समुदितौ इहौ न मुखौ। तो तत्कथं समुदितौ? या अहमित्युदितवाक् परा च सा परा वाक् या प्रकाश विमर्श महाप्रकाश विमर्श सामरस्यात्मिका भवति परा वाक्। सर्वादौ परावाची सर्वं मयूराण्डरसन्न्यायेन सम्पूर्णं अध्वप्रपञ्चं वा षट्त्रिंशत्तत्त्वात्मकं सृष्टिप्रपञ्चं वा तत्सर्वं तस्मिन् अव्यक्तरूपेण कलिलावस्थायां निगृहीतं वर्तते। वटदृष्टान्ते यथा वटस्य वटवृक्षं महानाकरः वटवृक्षः एकस्मिन् वटधान्यकणिकायां निहितं भवति। तो एवमेव परावाचि सम्पूर्णं सृष्टिप्रपञ्चं निहितं भवति। सा परावाक् या अहम् इति उदितवाक् परा च सा अहमर्थरूपिणी भवति परावाक्। अहं विवर्षात्मिका परावाक्। अकारमारभ्य हकारपर्यन्तानां वर्णाक्षराणां प्रत्याहृतं प्रत्याहारः भवति अहमर्थः। तत्र तस्मिन् सकारपर्यन्तम् अस्य सा परावाक् प्रकाश लुलितात्म विग्रह। प्रकाशेन लुलितो विच्छुरितोः विच्छुरणं प्रकाशस्य प्रसारः भवति। तेन प्रकाश लुलितात्म विग्रह प्रकाशस्य अतिरेके श्रूयताम्। अत्र परावाचि प्रकाशः यतो हि अर्थ शब्दार्थयोः समरसी भावः भवति परावाचि। किञ्चित् प्रकाशस्य उच्छरणं प्रकाशेन लुलितात्म तत्र प्रकाशात्मकः विग्रहः भवति। तत् प्रकाशात्मकः कथं? यतो हि आत्मविग्रह प्रकाशस्य किञ्चित् उच्छूनतायाः प्रकाशस्य किञ्चित् अतिरेकेण वर्तते। अतैव अतिरिक्त प्रकाशात्म विग्रह यद्यपि तत्र सामरस्यम् अखंड महाप्रकाश विमर्श सामरस्यात्मिका अवस्था भवति परावाक्। किन्तु तत्र किञ्चित् शिशिक्षोन्मेषेण पश्यन्ती दशायां किञ्चित् बहिर्मुखतया अवस्थितिर्भवति। तत् भवति प्रकाश लुलितात्म विग्रह। यद्यपि प्रकाशस्य परावाचि केवलं स्वप्रकाशात्मना अवस्थितिः, यदानीं विग्रह अर्थात् किञ्चित् उच्छलत्तायाः शिशिक्षायाः उन्मेषः भवति, तदानीं प्रकाश लुलितात्म विग्रह अर्थात् प्रकाशस्यैव प्राधान्येन तत्र विमर्शस्य किञ्चित् विमर्शः न प्रकाशस्य एव प्राधान्यं तत्र भवति। नो चेत् विग्रहात्मकत्वं न भवति। मूर्तं किमपि विग्रह यद्वा तत्र मूर्तिः तत् न सम्भवति। यौ मिथौ समुदितौ इहौन्मुखौ तदानीं प्रकाशविमर्शयोः शब्दार्थयोः किञ्चित् पार्थक्यं किञ्चित् किं भवति। द्विदलनन्यायेन पश्यन्त्यामङ्कुरीभूय परायामङ्कुरीभूय पश्यन्त्यां द्विदलीकृत। परायां यथा एक शब्दार्थयोः अविनाभावभूता स्थितिर्भवति, पश्यन्त्यां द्विदलीकृत। पश्यन्त्यां शब्दार्थयोः ईषत् स्फुटनं भवति। शब्दार्थयोः किञ्चित् वैषम्यं भवति, किञ्चित् पार्थक्यं भवति। यो मिथः समुदायित इवोन्मुखौ तत्र प्रकाशात्मकः विमर्शात्मिकाया भगवत्या प्रकाशात्मनः परमेश्वरस्य तत्तत् अध्वसम्बन्धात् उभयोः औन्मुख्यं भवति। यो मिथः समुदितौ इह औन्मुखौ
तौ षडध्व पितरौ श्रेये शिवौ षडध्व पितरम षडध्व प्रपंचस्य पितरौ तत्र सृष्ट्यादि हेतु अत्र शिवः षडध्वातीतः स एव शिवः षडध्वं यदानीं व्याप्नोति स एव शक्त्याकारः भवति शिवयोः अविनाभावात् षडध्वेपि यद्यपि षडध्व व्याप्त्यापि शिवः शिव एव भवति अतएव षडध्वावच्छिन्नं षडध्वातीतः उभयोः औन्मुख्यव्यपेक्षया अत्र कालिदासेन प्रोक्तं षडध्वपितरौ श्रयं श्रये शिवौ षडध्वपि यदि केवलं प्रकाशाध्वमात्रं तत्र प्रकाशस्य तु तत्र प्रकाशे तु नास्ति किमपि भेदसहिष्णुत्वं प्रकाशे न भवति तत्र नन्तरम्य भावः आश्रेय आधाराधेय भावः न भवति तो कः कम् आश्रयेत अत एव उभयोः ईषत् उन्मुखयोः षडध्वपितरौ षडध्वजनकौ शिवयोः एव आश्रयणं महाकविः स्वीकरोति ये एतावता किम् अभूत् पदसङ्गति इदानीमस्य व्याख्यामवलोकयामः या विमर्शरूपा शिवा अहमित्युदिता अहं शब्दाभिलाप्य अहम् इति प्रत्ययेन विमृश्यमाना च वाग्रूपा सा एव एवकारे च शब्दः या अहमित्युदिता वाक् परा च सा परायाः तत्र परा एव वाक् एकेन परा अङ्कुरीभूत अविभक्ता तु सा रूपा पश्यन्ति पश्यन्ति एक वर्तते यस्मिन् अस्मिन् भर्तृहरिकारिकायां सूक्ष्मा वाग् अनपायिनी सा सूक्ष्मा वाग् परा वाग् एव पश्यन्ति मध्यमा वैखर्यादि दशासु सम्प्राप्ताः परा एव भवति तस्यां कश्चिदपि तस्मिन् परावाचि विकारादिकं न भवति यतु अतएव विवर्तितं विवर्तते अर्थभावेन प्रक्रिया जगतः यथा तो तत्र विवर्तः भवति परावाक् एव पश्यन्त्यादिदशामापन्ना विवर्तते परा यथावत् तस्य परा वागात्मकं स्वरूपं यथावत् भवति तो एवं अहं शब्दाभिलप्य अहमिति प्रत्ययेन विमृश्यमाना च वाग्रूपा सा च सैव पुरा प्रोक्तम् अहमर्थ एव तत्र परावाचि अहमर्थः सर्वं व्याप्नोति अहमस्मीति सर्वेषां प्रत्ययः भवति न अहमस्मीति न कस्यापि प्रत्ययः भवति एवकारार्थे च शब्दः यद्वा साव तत्र अवधारणार्थं या परा च सा चकारः अत्र सावधारणार्थम् एवकारे च चकारशब्दः सा एव परावाक् एतावता प्रथमपङ्क्तौ किं प्रोक्तं विमर्शाध्वं निरूपितो यः प्रकाशलुलिता विमर्शाध्वे किं भवति वर्णाध्वः पदाध्वः और अपरः मन्त्राध्वः तो एतेषां वर्ण मंत्र पदं तृतीये भवति यः प्रकाशलुलितात्मविग्रह तत्र प्रकाशाध्वः भवति लुलित प्रकाशस्य लुलितात् उच्छरणं प्रकाशस्य विच्छुरणं व्याप्तिः यत्र अतिरिच्यते तद्भवति प्रकाशलुलितात्मविग्रहः अर्थात् तत्त्वाध्व कालाध्व भुवनाध्व एवं भुवनाध्वम् अध्व प्रकाशाध्व विग्रह तो उभयोः सामरस्यं वर्तते विमर्शाध्वभावं मापन्नायाः विमर्शशक्तिः भगवत्याः प्रकाशभावं प्रकाशाध्वभावं प्राप्तस्य परमशिवस्य उभयोः शिवयोः यः औन्मुख्यं यत् समुदितं तौ षडध्वपितरौ शिवौ श्रये अत्र तथा भूतः आत्मविग्रहो विच्छुरित एवं मिति एवं इह जगति सर्गात् प्राक् यौ पूर्वोक्तौ शक्तिशिवौ उन्मुखौ सर्गोन्मुखौ सन्तौ मिथः समुदितौ तौ षडध्वपितरौ षडध्वनाम भिन्न निमित्तोपादानत्वेन तत्र नाम षडध्वनाम्
अभिन्न तत्र षडध्वनाम अभिन्न निमित्त एवं विच्छेदः स्यात् अभिन्न निमित्तोपादानत्वेन पितरौ माता पितरौ जनकौ इति यावत् तान् तौ श्रये केवलं प्रकाशस्य स्वात्माभेदेन अभ्युपगमः प्रत्यभिज्ञानं वा शक्यते विमर्शशक्तिः तत्र विमर्शशक्तिः अपि तस्याः समाश्रयणेन यद्यपि प्रकाशात्मकस्य परमशिवस्य प्राप्तिर्भवति तो तथापि तत्र स्वात्माभेदेन न भविष्यति किञ्चित् भेदाग्रहपूर्वकं भविष्यति उभयोः सामरस्यात्मकत्वेन उभयोः अविनाभावं पुरस्कृत्य यदि आश्रयणं भवति तदैव अध्वातीतं प्रपञ्चं स्वात्मा अभ्युपगन्तुं शक्यते अध्वातीतं परमेश्वरम् अभ्युपगन्तुं शक्यते तो ये अस्य उपरि साधारणतया त्रिकशास्त्रे कृत्यभिज्ञाशास्त्रे तु भवति अनुत्तरैव शिवतत्त्वस्य उपरि अनुत्तरः एव मन्यते अध्वातीतो भवेत् शिवः तो अध्वातीतः यः शिवः स शिवः शक्तिसम्पृक्तः भवति शक्तिसवलितः भवति नो चेत् तस्य आत्मनः शिवत्वम् अपि स न जानीयात् लोष्टपाषाणादिवत् जडः स्यात् इति प्रत्यभिज्ञानदार्शनिकाः पितरौ माता पितरौ जनकौ इति यावत् शिवौ शिवा च शिवश्च शिवौ स्त्रीपुंवच च इत्येकशेषः सर्वाभीष्टसिद्धये बुद्ध्या समाहितया श्रये प्रपद्ये रद्भानश्च निरूपिता आगमेषु वर्णाकलापदं तत्त्वं मन्त्रो भुवनमेव च इत्यद्य षडकं देवेशी भाति त्वयि चिदात्मनि सौभाग्यहृदये त्वयि चिदात्मनि अद्वषडकं भाति यदि अध्वान्तरवर्ती शिवतत्त्वे शक्तितत्त्वे परिमितं षडध्वं स्यात् चेत् तदानीं कदानीं अध्वातीतं परमशिवं जनाः अभ्युपगन्तुं न शक्ष्यन्ते शक्तितत्त्वं षडध्वशतकेन भरितं शक्तितत्त्वं ज्ञात्वा तमेव शक्तितत्त्वं शिवेन अविनाभावभूतां ज्ञात्वा जनाः तत्र आश्रयणं प्रपद्ये आश्रयः नाम अत्र आश्रयः अत्र कश्चित् तौ षडध्व आश्रये नाम तस्य स्वात्माभेदेन विमर्शे अर्थे आश्रयः वर्तते अथ सर्गादौ शक्त्या समालिङ्गितः शिवः स्वाश्रितया सुधाकरया शक्तिं तर्पयन् सर्वं परिपूर्णं भारूपं पयोधिं जगत्सर्गाय विक्षोभये तौ षडध्व पितरौ षडध्व इत्यस्य सृष्टिः कथं भवति तत् आगमान्तरेभ्यः याचितमण्डलन्यायेन तत्र प्रतिपाद्यते सर्गादौ शक्त्या समालिङ्गितः शिवः स्वाश्रितया सुधाकलया शक्तिं तर्पयन् परिपूर्णं भारूपं पयोदधिं जगत्सर्गाय विक्षोभयन् मन्दरायत इति आगमोक्तमर्थं विशदीकरोति रुद्रमन्दर कर्मकस्वकर्तृभजनोपन्यासमुखेन तो भवसाद रुद्रमंत्र स्वशक्ति रूप भारूपपयोधिं जगत्सर्गाय तस्मिन् क्षोभम् उत्पाद्य तस्यां क्षोभम् उत्पाद्य त्रिगुणात्मिकां वा षडध्वात्मिकां वा प्रकाशविमर्शात्मिकां वा खडत्रिंशत्तत्त्वात्मिकां वा जगतीं सृष्टुकामः तस्मिन् शिक्षोन्मेष संपन्नः भगवान् शिवः स्वयं तस्मिन् मंदर यथा मंथाचलः समुद्रमंथने प्रयुक्तः तद्वत् पयोधिः शक्तिरूपिणीं पयोधिं परिभाव्य और तस्य मंथानं कुर्वाणः भगवान् शिवः रुद्रमंथर कर्मक स्वकर्तृभजनोपन्यासमुखेन तादृशं रुद्रम् अर्थात शिशुक्षुन् पुरा संपन्नः शिवः स्वमहिम्नि अवस्थितः विश्रान्ति दशामापन्नः शिवः आसीत् तस्य स्तवनं कृतं तदनन्तरम् उभयोः एव स्तवनं विहितं इदानीं
रुद्रमंदर मंधाजलरूपेण भगवान् रुद्रः शक्तिरूपविमर्शसागरं चित्सागरम् आलोडयति। तादृशं तर्पणसुधाकलाश्रयं रुद्रमंदरं स्फुटं भजे। शोभनम् जी सर। शक्तिनेत्रपरिणद्धमास्थितम् शक्तिनेत्रपरिणद्धमास्थितम् पूर्णभामयपयोधिमन्थताम् पूर्णभामयपयोधिमन्तताम् देवी तर्पणसुधाकलाश्रयम् देवी तर्पणसुधाकलाश्रयम् रुद्रमंदरमहं स्फुटं भजे। रुद्रमन्दरमहं स्फुटं भजे। मंदर इति मंथर एव तत्र अस्य मंथाचलः मंदराचलः इति अस्य बहवः पर्यायाः सन्ति। नेत्रं भवति यथा शक्तिनेत्रं, इदानीं यथा अत्र रूपकं वर्तते कस्य समुद्रमन्थनस्य। समुद्रमन्थने कूर्मपृष्ठे मंदराचलः, तस्योपरि भगवान् उपविष्टः, वासुकी नेत्ररूपेण तस्य तं मंथाजलं परिवेष्टते और देवाश्च असुराश्च अर्थात् वृत्ति असुराः भवन्ति प्रायशः। असुरा नाम असुरीयलोकेषु ये निवसन्ति ते रुद्रादि पिशाचान्ता पशवः परिकीर्तिता। ते भवन्ति रुद्र इति भुवनात् अधस्तनीया भवन्ति पशवः असुराः रुद्रादयः। ते कालाग्निपर्यन्तं ते रुद्रा भवन्ति। तस्य उपरि सकलादिषु प्रायशः मनुष्याः भवन्ति। विद्यातत्त्वम् आरभ्य शुद्धविद्याम् आरभ्य शिवपर्यन्तं तत्र किं भवन्ति विज्ञानप्रलयाकल विज्ञानाकल मंत्रा मंत्रमहेश्वराः शक्तिः शिवाः एवं विधाः तत्र अणवः निवसन्ति। तो शक्तिनेत्रपरिणद्धमास्थितम् अत्र उपरि यथा शक्तिसञ्चालनेन यथा शक्तिरूपी नेत्र परिणद्धं शक्तिरूपेण सन्धानरज्ज्वा मन्धाचलं किम् आलोड्यमानाः यत्र देवी तर्पणसुधाकलाशयं ततः एकः सुधायाः सुधाकला नाम परिणद् ह्रीं शक्ति डाकिन्यादि नवात्मना भावयन् तर्पयन्। तो स्वशक्ति तर्पण सुधा कलाशय सुधा अमृत रूप कला चंद्रमा तेन तर्पणपरः रुद्रमंदरम रुद्ररूपी मंथाचलम अहम भजे। प्रथमे श्लोके भगवान् रुद्रः शिवः षडध्वपितरौ द्वितीये षडध्वपितरौ उभयोः सामरस्यम् अभिष्टुतम्। इदानीं रुद्रः मंथाचलेन रुद्रं परिकल्प्य मंथराचलरूपेण तत्र विमर्शरूपशक्ति ज्ञान निर्मथनाभ्यासात् पापं दहति पाशं दहति पंडितः। तो एवं रुद्ररूपी मंथाचलम और शक्ति नेत्रेण शक्ति रज्ज्वा निबद्धः और वृत्ति भी विमर्शाकार वृत्ति भी और उभाभ्याम उभय विधाभ्याम वृत्तिभ्याम आकर्षितः आकर्ष्यमाणः यदानीं पूर्ण भावमय पयोधिनिधि पूर्ण भावमय पूर्णाहंता रूप समुद्रं यदानीं निर्वत्स्यते निर्वथन समुद्रस्य मंथनं कुर्वन्ति तदानीं ततः किं निर्गच्छति चंद्रमा। तो तेन चंद्रमसा अत्र ये बाह्य चक्रार्चनं कुर्वन्ति तो विशेषार्घ्यपात्रे कर्पूरशकलं दीयते तस्य नाम भवति चंद्रशकलम्। तेन चंद्रशकलेन विशेषार्घ्यपात्रे चंद्रशकलं निक्षिप्यते। तदनन्तरं तेन अभिमन्त्रितेन विशेषार्घ्यपात्रेण श्रीचक्रात्मिकाया भगवत्याः तर्पणं क्रियते। श्रीचक्रमपि षडध्वभरितम्। षडध्वनां श्रीचक्रे षडध्वभरितं चक्रं चिन्तयेत् सर्वसिद्धये एवं तन्त्रागमेषु लिखितं तस्मिन् चक्रे श्रीचक्रे षडध्वभरितं चक्रं भवति। तो तस्य तर्पणं क्रियते। देवी तर्पणसुधाकलाश्रयं देवी इति सम्बुध्यन्तं तर्पणसुधाकलाश्रयं तस्मिन् यत् चन्द्रशकलं यथा विशेषार्घ्यपात्रे देव्याः तर्पणादि विधौ निक्षिप्यते तथैव समुद्रमन्थनरूपी तत्र अस्य मन्थने
यह समुद्र यह चंद्रमा समुत्पन्नः तस्य सुधायाः कलायाः आश्रयं रुद्रम आश्रयं तं रुद्रं यह कलाम आश्रयति भाव तत्र सगुण रूपे शिवस्य उत्तमांगम अलंकरोति चंद्रमा। तो समुद्रादुत्पन्नः चंद्रमा यथा यह रुद्रस्य यम यस्य रुद्रस्य उत्तमांगम अलंकरोति तादृशं रुद्ररूपमंथरम् अहम स्फुटं भजे यस्य पदसंगति एवं भविष्यति। तर्पण सुधाकलाश्रयं शक्तेः तर्पणीया सुधाकला तदाश्रयं स्वाश्रिता सुधाकला स्वपरिणद्धीं शक्तिः डाकिन्यादिनवात्मना भावयन् तत् एका एव शक्तिः डरलकसः अत्र तु डाकिन्यादि येषां क्रमः भिन्नं वर्तते। अस्मिन् क्रमे अग्रे अस्य अध्ययनं कुर्मः। इदानीं श्रीविद्याक्रमे तु डाकिनी रागिनी लागिनी कागिनी यागिनी हागिनी सागिनी एवं एव क्रमः स्वीकृतः महाकविना। तत्र मन्ये अस्य कश्चित् भिन्न आद्यायाः क्रमे एतासां योगिनीनां क्रमः किञ्चित् भिन्नं वर्तते। एतान् तर्पयन् रुद्रमन्थर रुद्र एव मन्दरः तन्नाम्ना पर्वतः तमहं स्फुटं ध्यानेन स्वहृदये प्रादुर्भूतं भजे समाविशामि इत्यर्थः। अत्र भजनं नाम समावेशः पूर्णाहन्ताया समावेशः सुधाकलया शक्तिस्तर्पणं चोक्तं योगिनी हृदये पूजा संकेत निरूपण प्रकरण विधिते तु पुनर्द्रव्ये षोडशेन्दुकला यजेत। तो पुनर्द्रव्ये द्रव्ये तत्सर्वम् तत्र अभिमन्त्रणादिकं कृत्वा षोडशेन्दुकलाः यजेत अमृतेशीं च तन्मध्ये भावेति च नवात्मना अमृते अमृते अमृतोद्भवे अमृतेश्वरी अमृतं श्रावय श्रावय इत्यादि मंत्रेभ्यः अमृतेश्वर्या भावना तंत्र नवात्मना तो देवी तर्पये धातु देवता भवति। ये योगिनी हृदयं भवति विश्वसारी तंत्रस्य वामकेश्वर तंत्रस्य भागः अंतर वामकेश्वर तंत्रे। तो नवात्मता नवयोगिनीनां नवशक्तीनां धातुदेवता तत्र धातुनाथानां यद्यपि अत्र पूजा संकेते तत्र डागिनी रागिनी हागिनी लागिनी यागिनी सागिनी त्वग अजृग मांस मेदो मज्ज अस्थि मज्जा शुक्ल धातु नाम अधिदेव्यः संत एतासां तर्पणस्य विधानं वर्तते। किन्तु अग्रे स्वयं अस्मिन्नेव काव्ये योगिनीनां क्रमः भिन्नं वर्तते। आनंद भैरवं वोषडन्तेन च तर्पयेत् व्याख्यातं च एदम् अमृतानन्दनाथेन षोडशेन्दुकला यजेत क्रमाद् अकारादि षोडश स्वरात्मिका। तो षोडश स्वरात्मिका कला केवलं तद्धातु संबंधिनी विशुद्धि चक्राधिष्ठिताः ये आदि विसर्गान्ता षोडश कलाः भवन्ति। तदुक्तं स्वच्छन्द संग्रहे आदिकात्यन्तिका सौम्या कला षोडश कीर्तिता। तो आदि ककारादि कादियन्तिका सौम्या कला षोडश कीर्तिता तासां नामानि वक्ष्यामि शृणु सर्वांग सुंदर अमृता मानदा पूषा पुष्टि प्रीतिर्महेश्वरी रेवती रेमती चैव श्रीकांति शसुदा तथा यद्यपि अस्माकं क्रमे अमृता मानदा पूषा तुष्टि पुष्टि ये किं वर्तते रामसलाई महाभाग अत्र भेदः क्रमभेदः वर्तते। तथापि क्रमभेदे सत्यपि एक एव प्रसंग तत्र बहुभेदः नास्ति नाम एव भेद। अभिनव गुप्ताचार्यः लिखति माहेश्वर अभिनव गुप्ताचार्य तंत्रालोके लिखति अत्र देवीनां नामादि भेदः तत्र बहु विवादः मा भूत् नामादि भेदेषु न यत्कमपि तत्र एक एव जनाः भिन्नेन नाम्ना तत्र संबोध्यते तत्र यहापि नामस्य अत्र आग्रहः नास्ति तंत्रालोके एवं लिखितम् इहापि अमृता मानदा पूषा तुष्टि पुष्टि शुभेश्वरी कीर्ति कांतिश्च एवं पूर्णामृता एवं आहत्य 10 कला भवन्ति। अत्र रेवती रेमती श्री कांति सुधा ज्योत्स्ना हेमवती छाया संपूरिता रामा श्यामा इति कलानाम् अविधानानि सन्ति।
लौकिक्याः लोकलोचनतर्पणहेतुभूतायाः सुधाप्रधानायाः चंद्रकलायाः आश्रयो रुद्र इति पुराणादियुक्तम न विस्मर्तव्यम। तो एकस्तु रुद्रः समुद्रात् यथा समुद्रात् निन्वथनेन चंद्रमा समुत्पन्नः तत्पुरा एव प्रोक्तो कालिदास चंद्र इत्यनेन स चंद्रः कालिदासः स्वयं अहमेव चंद्रः इति पुरा कालिदासः प्रतिज्ञातवान्। अपरः चंद्रः यः एकश्चंद्रः शिवस्य जटामकुटम् अलङ्करोति चंद्रशकलम्। तृतीयः भवति ये तत्र अमृता मानदा तुषा पुष्टि तुष्टि रति धृति इत्यादि विशुद्धि चक्र संबंधी विशुद्धि चक्रस्य षोडशदलेषु एतासाम् अकारादि अहकार वर्णाक्षराणाम् अधिष्ठात्र्यः भवन्ति। तासामपि तत्र चन्द्रमा चन्द्रशकल इति पदेन उल्लेखः कृतः। सुधा प्रधान तत्र सुधादेवी सामान्य विशेषर्घ्यपात्रे सुधादेवी आवाह्यते। अमृतपिशितिकलशहस्तद्वया सुधादेवीं तर्पयामि। तस्य सुधादेवी ये पुरायत मूले ये लिखितं तर्पणसुधाकलाश्रयम् अत्र श्रीचक्रार्चनादौ सुधादेव्याः एव अत्र उल्लेखः भवितुं शक्नोति। आनन्दभैरवं वोषणन्तेन च तर्पयेत्। अच्छा अस्य जातः लौकिक्या लोकलोचनतर्पणहेतुभूतायाः सुधाप्रधानायाः चन्द्रकलायाः आश्रयो रुद्र इत्यपि। और तृतीय जो चंद्रः यत् भवति यत् चंद्र भगवतः परमेश्वरस्य जटामकुटम् अलङ्करोति स च चंद्रः अत्र सुधा इति पदेन सुधाशकल तर्पणसुधाकलाश्रय इति पदेन निर्दिश्यते। यतो हि मंदर प्रायशः यतः चंद्रमा कश्चित् अचलस्य पर्वतस्य पृष्ठतः उदीयमानः चंद्रः भवति। एवमेव शिवस्य जटामकुटम् अलङ्कुर्वाणः चंद्रशकलं सर्वेभ्यः अतीव स्तूयते। एवं अतएव कालिदास अतएव अत्र प्रोक्तं रुद्रमन्दर अहं स्फुटं भजे। तर्पणसुधाकलायाः आश्रयः यस्य उत्तमाङ्गः तादृशं रुद्रं रुद्ररूपमन्दरम् अहं भजे। तत्र भज सेवायां भज इति भज शब्द भज पदस्यापि बहवः भज धातोः बहवः अर्थाः सन्ति। तेषु कमपि अन्यतमम् अर्थः कश्चित् अन्यतमः अर्थः अत्र प्रयुज्यते। भजे भजामि सेवे यजेत लौकिक साम्प्रतं सर्वात्मकं चित्तत्वं हार्दाकाशे बुद्ध्या परिच्छिद्य नमति। सर्वादौ अत्र स्थूल क्रमेण अवतार क्रमेण सूक्ष्म कारणावस्थापन्नः सूक्ष्मावस्थापन्नः स्थूलावस्थापन्नः तत्र परमेश्वरस्य तत्तत् संसर्गोपाधि भेदेन परमेश्वरस्य तत् अधिकार भेदेन यादृशं रूपं यादृशेन जनैः जनानां बोधगम्यः स्यात् बुद्धिगम्यः स्यात् तादृशं रूपम् उत्तरोत्तरं ज्ञापयिष्यति। यो भवति वा यस्तथेश्वरो यो भवति यस्तथेश्वरो यो भवद्भवति यस्तथेतरो अच्छा तथेतरो यो भविष्यति पृथक् क्रियो जनः यो भविष्यति पृथक् क्रियो जनः तत्र यो धर्महन्तया तत्र यो धर्महन्तयैक्या ऐकया सन्तमस्यैरन्द्र आनतः। सन्तमस्मि हृदिरन्दर आनतः। आदौ पुरा किं प्रोक्तमासीत् त्रिकालातीतत्वं त्रिकालाबाध्यत्वं को प्रोक्तं त्रिकालाबाध्यत्वं प्रोक्तमासीत् समभावदं शिवं दृक्क्रिया वपुर दृक्क्रियापदं सन्तमेमि समभावदं शिवं। तत्र सन्तमेमि समभाव इत्यत्र शिवस्य
त्रिकाला अनवच्छिन्नत्वं प्रतिपादितम्। अत्र त्रिकालव्याप्तिः अपि प्रतिपाद्यते। यो भवत् पुरा यद्भवत् अत्र सृष्टेः सृष्टिश्रोन्मेषात् पूर्वं यः आसीत् अभवत् भवति इदानीं सृष्टिं व्याप्नोति प्रपञ्चावच्छिन्नत्वेन अध्वव्याप्तम् अध्वानं षडध्वं व्याप्य यः स्थितः यो भवति यश्च यः तथा इतरो यो भविष्यति यश्च अग्रे भविष्यति। त्रिकाला अनवच्छिन्नत्वं प्रतिपाद्य इदानीं त्रिकालेषु व्याप्तिम् अनुसन्धाय यः व्याप्ति त्रिकालेषु व्याप्तः पृथक् जनः तत्र यो धर्महन्त एकया अहन्ता यो तत्र एकया अहन्तया अधरम् अदधाम् एकया अहन्तया तसद्वितीय इदन्ता वर्ज्यम् इदन्ता संकोच स्पर्शरहिताया पूर्णाहन्तायाः स्पारः सन्तमस्मि हृदयरन्ध्रे हृदयकमले तम् आनतोऽस्मि। तो यस्य योजनो भवति यश्च ताभ्यां पृथक् क्रियो भिन्नरूपो जनो भविष्यति। अत्र अस्य व्याख्यापि अतीव रमणीया वर्तते। त्रिकाला अनवच्छिन्नं परमेश्वरं निरूप्य तदनन्तरं त्रिकालेषु त्रिकालव्याप्तं परमेश्वरं हृदयकमले हृदय यत्पुरा सख्यहान अमुना हि दृश्यते तत्र एकान्ततः ये शिवात्मैक्यं विच्छन्ति शिवं स्वात्मा भेदेन अभ्युपगन्तुम् इच्छन्ति तेषां कृते भेदादि संकोचरहितः शिवः। इदानीं किञ्चित् षडध्वपितरौ श्रये तत्र अधिकारतारतम्येन यह साक्षात् शिवं स्वात्मा भेदेन प्रकाशात्मनं नित्यशुद्धबुद्धस्वरूपं स्वप्रकाशात्मानं ससंविदाकारं शिवं अभ्युगन्तुं न शक्नुवन्ति तेषां कृते तत्र प्रक्रियादिदशासु प्रक्रिया षडध्वरीत्या षडध्वपितरौ श्रये इत्यादि रीत्या किञ्चित् भेदाग्रहम् अवलम्ब्य प्रतिपादनम्। इदानीं हृदयकमले पुरा सख्यहानमोना ये दृश्यते हृदयकमले अविद्यया आच्छन्नं यत् शिवतत्त्वम् आसीत् यद्या अविद्यायाम् अवच्छिन्नं शिवतत्त्वं स्वप्रकाशात्मा शुद्धं शिवतत्त्वं उभयोः यत् सख्यम् आसीत् तस्य हानिप्रसङ्गम् उत्थाय इदानीं ये तत्र अनधिकृता सात्माभेदेन अभ्युपगन्तुं ये अनधिकृता यद्वा शक्तिपातादिविधौ यद्वा बहिर्मुखतया तेषाम् उपकाराय इदानीं किञ्चित् स्थूलं रूपं परमेश्वरस्य गुहा अवच्छिन्नं ध्येयाकारतामापन्नं रूपं प्रतिपादयिष्यति महाकविः। अस्य विवरणं विचारः श्वः भविष्यति। ओं नमोऽहं पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओं नमः शिवाय सततं पंचकृत्यविधायिने चिदानन्दघनस्वात्म परमार्थावभाग। नमो नमः नारायण नमो नमः मुक्ता जी कैसे माँ जय आपकी कृपा है बस। You are center point of universe, as you know. You are knowing, I knowing also. Go ahead, love you deeply and respect you deeply without any words. You are all in all, you are central point of universe, my view. Go ahead, pranama hadna pranama. Jai